ॐ नमो भगवते वासुदेवाय। चतुर्थस्कन्धः चतुर्विंशोऽध्यायः। प्रभुनन्दकुमारो मे स्वामिनी वृषभानुजा। कृतार्थोऽहं कृतार्थोऽहं न संशयः। मैत्रेय उवाच विजिताशोधिराजासीत् पृथुपुत्रः पृथुस्रवः। यवीयोभ्यो ददात् काष्ठा भ्रातृभ्यो भ्रातृवत्सलः। हर्यच्छायादिशत्प्राचीं धूम्रकेशाय दक्षिणां प्रतीचिं ब्रकसंज्ञाय तुर्यां द्रविणसे विभुः। अंतर्धानगतिं सक्राल् लब्ध्वान्तर्धानसंज्ञितः। अपत्यत्रयमाधत्त शिखण्डिन्यां सुसम्मतम्। पावकः पवमानश्च शुचिरित्यग्नयः पुरा। वसिष्ठशापादुत्पन्नः पुनर्योगगतिं गतः। अंतर्धानो नभस्वत्यां हविर्धानमविन्दत। य इन्द्रमस्वहर्तारं विद्वानपि न जग्निवान्। राज्ञां वृत्तिं करादान दण्डशुल्कादिदारुणां। मन्यमानो दीर्घसत्र व्याजेन विससर्जः। तत्रापि हंसं पुरुषं परमात्मानमात्मदृक्। यजंस्तल्लोकतामाप कुशलेन समाधिना। हविर्धानाद्यविर्धानि विदुराशूतषट्सुतान्। बर्हिखदं गयं शुक्लं कृष्णं सत्यं जितव्रतम्। बर्हिखत्समुहाभागो हविर्धानिः प्रजापतिः। क्रियाकाण्डेषु निष्णातो योगेषु च कुरुद्वः। यस्येदं देवयजन मनुयज्ञं वितन्वतः। प्राचीनाग्रही कुशैरासीदास्त्रतं वसुधातलम्। सामुद्रीं देवदेवोक्ताम् उपयेमे सतद्रुतिं। यां वीक्ष्य चारु सर्वाङ्गीं किशोरीं सुट्वलङ्कृतां। परिक्रमन्ती मुद्वाहे चकमेऽग्निः सुकीमिव। विबुधासुर गन्धर्व मुनिसिद्धनरोरगाः। विजिताः सूर्यया दिक्षु क्वलयन्त्यैव नूपुरैः। प्राचीनबर्हिखः पुत्राः सतद्रुत्यां दशाभवन्। तुल्यनामव्रताः सर्वे धर्मस्नाताः प्रचेतसः। पित्रादिष्टाः प्रजासर्गे तपसेर्णवमाविशन्। दशवर्षसहस्राणि तपसार्चस्तपस्पतिं। यदुक्तं पथि दृष्टेन गिरिशेन प्रसीदता। तद्ध्यायन्तो जपन्तश्च पूजयन्तश्च संयताः। विदुर उवाच प्रचेतसां गिरिस्त्रेण यथासीत् पथि संगमः। यदुताह हरः प्रीतस्तन्नो ब्रह्मन् वदार्थवत्। संगमः खलु विप्रर्षे शिवेनेह शरीरिणां। दुर्लभो मुनयो दद्युरसंगाध्यमभीप्सितम्। आत्मा रामोऽपि यस्त्वस्य लोककल्पस्य राधसे।
शक्त्या युक्तो विचरति घोरया भगवान् भवः। मैत्रेय उवाच प्रचेतसः पितुर्वाक्यं शिरसादाय साधवः दिशं प्रतीचिं प्रययुस्तपस्यादृतचेतसः समुद्रमुपविस्तीर्णम् अपश्यन् समुहत्सरः महन्मन इव स्वच्छं प्रसन्न सलिलाशयम् नीलरक्तोत्पलाम्बोज कल्हारेन्दीवराकरं हंससारसचक्राव्य कारण्डवनिकूजितं मत्तभ्रमरसौर्स्वर्य हृष्टरोमलताङ्घ्रिपं पद्मकोशरजोदिच्छु विक्षेपत्पवनोत्सवम् तत्र गान्धर्वमाकर्ण्य दिव्यमार्गमनोहरं विसिस्म्यो राजपुत्रास्ते मृदङ्गपणवाद्यनु तर्येव सरसस्तस्मान् निष्क्रामन्तं सहानुगम् उपगीयमानममर प्रवरं विबुधानुगैः तप्तहेमनिकायाभं सितिकण्ठं त्रिलोचनं प्रसादसुमुखं वीक्ष्य प्रणेमुर्जातकौतुकः स तान् प्रपन्नार्तिहरो भगवान् धर्मवत्सलः धर्मज्ञानशीलसम्पन्नान् प्रीतः प्रीतानुवाचः। रुद्र उवाच यूयं वेदि खदः पुत्रा विदितं वश्चिकीर्षितम् अनुग्रहाय भद्रं व एवं मे दर्शनं कृतं यः परं ब्रह्मसः साक्षात् त्रिगुणाजीवसंज्ञितात् भगवन्तं वासुदेवं प्रपन्नः स प्रियो हि मे स्वधर्मनिष्ठः शतजन्मभिपुमान् विरिञ्चितामेति ततः परं हि माम् अव्याकृतं भागवतोऽथ वैष्णवं पदं यथाहं विबुधः कलात्यये। अथ भागवतायूयं प्रियास्थ भगवान् यथा न मद्भागवतानां च प्रेयानन्योऽस्ति करिचित् इदं विविक्तं जप्तव्यं पवित्रं मङ्गलं परं निःश्रेयसकरं चापि श्रूयतां तद्वदामि वः। मैत्रेय उवाच इत्यनुक्रोशहृदयो भगवानाहताञ्शिवः बद्धाञ्जलीन् राजपुत्रान् नारायणपरो वचः। रुद्र उवाच जितं त आत्मविद्धुर्य स्वस्तये स्वस्तिरस्तु मे भवताराधशाराद्धं सर्वस्मा आत्मने नमः। नमः पंकजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे संकर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो नमो निरुद्धाय ऋषिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिखदे नमः। नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे नम ऊर्ज एकेत्रय्याः
पतये यज्ञरेतसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेखाय स्थवीयसे नमस्त्रैलोक्यपालाय सह ओजो बलाय च अर्थलिंगाय नभसे नमोऽन्तर्बर्हिरात्मने नमः पुण्याय लोकाय अमुष्मै भूरिवर्चसे प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो अधर्म विपाकाय मृत्यवे दुःखदाय च नमस्त आशिषामीश मनवे कारणात्मने नमो धर्माय बृहते कृष्णाया कुण्ठमेधसे पुरुषाय पुराणाय सांख्ययोगेश्वराय च शक्तित्रयसमेताय मीडुखे अहङ्कृतात्मने चेत आकूतिरूपाय नमो वाचो विभूतये दर्शनं नो दिदृक्षूणां देहि भागवतार्चितं रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनम् स्निग्धप्रावृट्घनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायत चतुर्बाहुं सुजातरुचिराननां पद्मकोशपलाशाक्षं सुन्दरभ्रूसुनासिकं सद्विजं सुकपोलास्यं समकर्णविभूषणम् प्रीतिप्रहसितापाङ्ग मलकैरुपशोभितं लसत्पङ्कजकिञ्जल्क दुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलय हारनूपुरमेखलं शङ्खचक्रगदापद्म मालामण्युक्तमर्धिमत् सिंहस्कन्धत्विषो बिभ्रत् सौभगग्रीवकौस्तुभं श्रियानपायिन्या क्षिप्त निकखास्मोरसोल्लसत् पूररेचकसंविघ्न बले बल्गुदरोदरं प्रत्यसङ्क्रामयद्विश्वं नाभ्यावर्तगभीरया श्यामशौल्यधिरोचिष्णु दुकूलस्वर्णमेखलं समचार्वङ्घ्रिजङ्घोरु निम्नजानुसुदर्शनम् पदासरत्पद्मपलासरोचिषा नखद्युभिर्नोऽन्तरघं विधुन्वता प्रदर्शय स्वीयमपास्तसाद्वशं पदं गुरुमार्गगुरस्तमोजुषाम् एतद्रूपमनोध्येयम् आत्मशुद्धिमभीप्सतां यद्भक्तियोगो भयदः स्वधर्ममनुतिष्ठतां भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनां स्वाराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः तं दुराराध्यम् आराध्य सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत् पादमूलं विना वही यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन् वीर्य शौर्य विस्फूर्जित भ्रुवा क्षणार्धेनापि तुलये न स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः
अथानघाङ्घ्रेस्तव कीर्तितीर्थयोरन्तर्बहिः स्नानविधूतपाप्मनां भूतेष्वनुक्रोशसु सत्त्वशीलिनां स्यात्सङ्गमोऽनुग्रह एष नस्तव न यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायां च विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिं यत्रेदं व्यज्यते विश्वं विश्वस्मिन्नवभाति यत् तत्त्वं ब्रह्म परज्योतिराकाशमिव विस्तृतम् यो माययेदं पुरुरूपया सृजद् बिभर्ति भूयः क्षपयत्यविक्रियः यद्भेदबुद्धिः सदिवात्मदुःस्थया तमात्मतन्त्रं भगवन् प्रतीमहि क्रियाकलापैरिदमेव योगिनः श्रद्धान्विताः साधु यजन्ति सिद्धये भूतेन्द्रियान्तः करणोपलक्षितं वेदे च तन्त्रे च त एव को वेदः त्वमेक आद्यः पुरुषः सुप्तशक्ते स्तया रजसत्वतमो विभिद्यते महानहं खं मरुदग्निवार्धरः सुरर्षयो भूतगणा इदं यतः सृष्टं स्वशक्ते दमनुप्रविष्टश्चतुर्विधं पुरुमात्मांशकेन अथो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते रसिकैर्मधुसारगं यः स एष लोकानतिचण्डवेगो विकर्षसि त्वं खलु कालयानः भूतानि भूतैरनुमेय तत्त्वो घनावलिर्वायुरिवाविशय्य प्रमत्तमुच्चैरितिकृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं त्वमप्रमत्तः सहसा विपद्यसे क्षुल्लेलिहानो हिरिवाखुमन्तकः कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेव मान व्ययमानकेतनः विशङ्कयास्मद् गुरुरर्चति स्म यद् विनोपपत्तिं मनवश्चतुर्दश अथ त्वमशिनो ब्रह्मन् परमात्मन् विपश्चितां विश्वं रुद्रभयध्वस्त अकुतश्चिद्भयागति इदं जपत भद्रं वो विशुद्धा नृपनन्दनः स्वधर्ममनुतिष्ठन्तो भगवत्यर्पिताशयः तमेवात्मानमात्मस्थं सर्वभूतेष्वस्थितं पूजयध्वं गृह्णन्तश्च ध्यायन्तश्चासकृद्धरिं योगादेशमुपासाद्य धारयन्तो मुनिव्रतः समाहितधियः सर्व एतदभ्यसताद्रतः इदमाह पुरास्माकं भगवान् विश्वस्रक्पतिः भृग्वादीनाम् आत्मजानां सिस्रच्छुः संसिस्रच्छतां ते वयं नोदिताः सर्वे प्रजा सर्गे प्रजेश्वरः अनेन ध्वस्ततमसः सिस्रक्ष्मो विवधा प्रजः अथेदं नित्यदा युक्तो जपन्नवहितः पुमान्
अचिराश्रेय आप्नोति वासुदेवपरायणः श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परं सुखं तरति दुष्पारं ज्ञाननौर्व्यसनार्णवम् य इमं श्रद्धया युक्तो मद्गीतं भगवत्स्तवम् अधीयानो दुराराध्यं हरिम् आराधयत्यसौ विन्दते पुरुषो मुष्माद् यद्यदिच्छत्य सत्वरं मद्गीतात् सुप्रीता श्रेयः सामेकवल्लभात् इदं यः कल्य उत्थाय प्राञ्जलिः श्रद्धयान्वितः शृणुयात् श्रावयेन्मर्त्यो मुच्यते कर्मबन्धनैः गीतं मयेदं नरदेवनन्दनः परस्य पुंसः परमात्मनस्तवं जपन्त एकाग्रधियस्तपो महच्चरध्वमन्ते तत आप्स्यथेप्सितम्। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रगीतं नाम चतुर्विंशोत्सवः श्रीकृष्णार्पणमस्तु। ओम नमो भगवते वासुदेवाय।